वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः
निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये
सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः
निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्डमहाकाये सूर्यकोटिसमप्रभः
समप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा। वक्रतुण्ड महाकाये सूर्यकोटिसमप्रभः निर्विघ्नं कुरु मे देवे सर्वकार्येषु सर्वदा।